ॐ ॐ ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतं तथा संरक्षणं कुर्याम विश्वं शान्ति समन्वितम्। नमो नमः। मम नाम मीनाक्षी। अहं साण्ड्रमान् संस्कृतकेन्द्रस्य कार्यकर्त्री अस्मि। मासिकभाषणमाला शृङ्खलायाः अङ्गत्वेन आयोजिते अद्यतने कार्यक्रमे भवतां सर्वेषां हार्दं स्वागतम् अस्ति। आञ्जनेयः कथं वा समुद्रम् अपारयत् इत्यस्मिन् विषये अस्मान् बोधयितुम् अद्य पद्मावती रामनाथपुत्री विद्याभगिनी समागता अस्ति। आदौ तस्याः लघु परिचयं कारयामि। संस्कृतभारत्याः विभागेषु अन्यतमः दूरस्थशिक्षणं येन प्रवेशादिपरीक्षाणां पाठनपरीक्षादिव्यवस्थाः क्रियन्ते। तस्मिन् विभागे कार्यरता सती भगिनी अधुना अट्लाण्टानगरे वसति। इतः 22 संवत्सरेभ्यः पूर्वम् अस्मिन् एव दीर्घसप्ताहान्ते पावनी इति आवासीयशिबिरात् संस्कृतभाषणयात्राम् आरब्धवती। 12 संवत्सरेभ्यः पूर्वं संस्कृते स्नातकपदवीं प्राप्तवती। तस्मिन् एव संवत्सरे संस्कृतभारत्याः बेकराजः मण्डूकः इति बालकेभ्यः पुस्तकं प्रकाशितवती। भाषाकौशलं सम्भाषणकौशलं च वर्धयितुं सम्भाषणसमयः प्रतिदिनं 5 वाक्यानि, शुक्लैकादशी पारायणम् इति भिन्नविकल्पेषु स्वं छात्रान् च प्रेरयति। अधुना महाभारतस्य पठनेन मोदमाना तस्मिन् अन्यान् अपि प्रेरयति। नमस्ते भगिनी, भवत्याः हार्दं स्वागतम् अस्ति। ॐ श्री महागणपतये नमः। या कुन्देन्दुतुषारहारधवला, या शुभ्रवस्त्रावृता, या वीणावरदण्डमण्डितकरा, या श्वेतपद्मासना, या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा पूजिता, सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। नमो भगवते मात्रे पित्रे च नमः। नमो गुरुभ्यः नमः सभायै। रामायणकर्त्रे वाल्मीकये नमः। रामायणनायकाय सीतापतये नमः। रामदूताय आञ्जनेयाय नमः। रावणः सीताम् अपहृतवान्। स लक्ष्मणः श्रीरामः ताम् अन्विषन् किष्किन्धां प्राप्नोत्। ततः आञ्जनेयस्य अपारसेवां सुग्रीवस्य सख्यं च प्राप्नोत्। आदिकाव्ये रामायणे सुन्दरकाण्डे प्रथमः सर्गः आञ्जनेयस्य समुद्रलङ्घनं वर्णयति। तत्र प्रथमेषु 44 श्लोकेषु सुन्दरतया कवित्वेन च विविधशास्त्रज्ञानं प्रदर्शयन् आदिकविः वाल्मीकिः लङ्घनस्य आरम्भस्थितिम् अस्माकं नेत्रयोः पुरतः आविष्करोति इव। ईदृशवर्णनं तु समग्रे काव्ये दृश्यते। रामदूतस्य लङ्घनं कथम् अभवत्
कियान् लङ्घनकालः, मार्गे तस्य सहचारिणः के? कुतूहलं शमयितुं वयं वानरश्रेष्ठम् अनुगच्छामः, परन्तु अस्माकं मन्दगत्या। आञ्जनेयः शतस्य योजनानां पारं कृत्वा लङ्कां प्राप्तुं मतिम् अकरोत्। न केवलं लङ्काप्राप्तिः, परन्तु तत्र सीताम् अन्विष्य ततः प्रत्यागमनम् अपि कार्यम् आसीत्। अतः सः महेन्द्रपर्वतात् स्वं बाणवत् चालयितुम् उद्युक्तः अभवत्। महिमासिद्ध्या महद्रूपं स्व्यकरोत्। सर्पाः, शिलाः, मृगपक्षिणः, ओषधिवनस्पतयः, विद्याधराः, सिद्धपुरुषाः च इति सर्वविधपर्वतस्थाः एतेन महत्कर्मणा अतिबाधिताः अभवन्। पर्वतः अपि महदाकारयुक्तस्य हनूमतः भारेण, तस्य श्रमेण च पीडितः किञ्चित् कम्पनं प्राप्नोत्। वर्धितस्य तन्महाकपेः शिरसा, उरसा, पादैः, लाङ्गूलेन च मृगाः, खगाः, पादपाः च क्षिप्ताः, हताः, भग्नाः वा अभवन्। तथापि सः पर्वतः सौन्दर्येण आवृतः। वृक्षेभ्यः मकरन्दभरितानि नानावर्णानि च पुष्पाणि सर्वत्र विकीर्णानि। सुगन्धः सर्वत्र व्याप्नोत्। भ्रमराणां ह्रीङ्कारः अपि परिसरम् आपूरयत्। एवं सति आकाशे समागताः ऋषयः विद्याधराणां कुतूहलं सान्त्वयन्तः मारुतात्मजस्य रामदूतकार्यम् अघोषयन्। सीतां कथमपि कुतश्चित् आनेष्यामि, अन्यथा साक्षात् सलङ्कं रावणम् आकृष्य रामसमीपं पातयामि इति सः वीर्यवान् अपि प्रतिज्ञाम् अघोषयत्। ततः सः लाङ्गूलेन चरणाभ्यां बाहुभ्यां च सहसा पर्वतं पीडयन् उत्पपात। यथा वेगवान् गरुडः उड्डयेत, यथा रामस्य धनुषः तस्य बाणः उत्सरेत्, तथा रामदूतः आञ्जनेयः रामकार्ये प्रवृत्तः खगवत् वियति गमनम् आरभत। महेन्द्रपर्वतात् उत्पतितः आञ्जनेयस्य प्लवनवेगेन पुष्पिताः वृक्षाः उन्मीलिताः। ते पादपाः च सुन्दरदृश्यानि जनयन्तः दूरं तम् अनुगत्य अधः लवणार्णवे सौन्दर्यं प्रसारयन्तः न्यमज्जन्। वृक्षाणाम् आप्रच्छनं सन्तीर्य आञ्जनेयः खगः सन् अडयत। तस्य छाया लवणार्णवे सुन्दरी विस्तीर्णा च अदृश्यत। अत्र किञ्चित् विरामं स्वीकृत्य द्वे पुरातने घटने स्मरणपथम् आनयामः। पुरा कदाचित् इक्ष्वाकुवंशीयराजा सगरः अश्वमेधयागदीक्षितः 60,000 पुत्रान् यागाश्वरक्षणाय प्रेषितवान्। परन्तु तान् सर्वान् अपि अतिक्रम्य अश्वः अदृश्यतां गतः। तम् अश्वम् अन्विषन्तः ते सगरपुत्राः भूमिं खनन्तः पातालपर्यन्तं गतवन्तः। अश्वे प्राप्ते कस्मादपि प्रमादात् भस्मीभूताः अभवन्। तेषां सगरपुत्राणां मोक्षणार्थं तन्नप्ता भगीरथः गङ्गां पातालपर्यन्तम् अनयत्। तावता सागरः महान्तम् आकारम् आप्नोत्। अतः सागरः स्वम् इक्ष्वाकुवंशस्य अधमर्णः मनुते। एषा प्रथमा घटना। पुनश्च पुरा कदाचित्
पर्वताः पक्षयुक्ताः आसन्। स्वैरं नभसि उड्डयमानाः भूमिम् अवतरन्तः ते जन्तून् मनुष्यान् च त्रासयन्ति स्म। ऋषीणां क्लेशं पश्यन् क्रुद्धः इन्द्रः पर्वतानां पक्षान् वज्रायुधेन अखण्डयत्। मेनादेव्याः अपत्यं मैनाकः आत्मरक्षणाय सागरम् आश्रितवान्। वायुदेवस्य साहाय्येन त्वरया च सागरं प्राप्तः तस्मिन् निमग्नः च वज्रायुधात् रक्षितः अभवत्। एते द्वे पुरातने घटने अधुना रामकार्यसिद्ध्यर्थं हनूमतः पराक्रमस्य निरूपणार्थं च हेतूभवतः इति शीघ्रमेव प्रकटितं भवति। तस्य रामदूतस्य वायुपुत्रस्य लङ्घनं वीक्ष्य सागरः साहाय्यं विधातुकामः अभवत्। स्वस्मिन् निमग्ने मैनाके कृतज्ञताम् उद्बोधयन् वायुपुत्रं प्रति आतिथ्यनिवेदनम् उपादिशत्। यथा पिता हिमवान् उत्तरस्यां दिशि तोयनिधि अवगाह्य पृथिव्याः मानदण्डः इव तिष्ठति, तथा मैनाकः इदानीं सागरम् अवगाह्य बृहदाकारं प्राप्य हनूमतः मार्गमध्ये उदतिष्ठत्। उत्थितं पर्वतं विघ्नं मन्यमानः मनोजवः तं हस्तेन प्रहृत्य अग्रे गन्तुं प्रायतत। तत् पराक्रमेण सन्तुष्टः मैनाकः मनुष्यरूपी सन् स्वस्य शिखरेषु वायुपुत्राय प्रत्यक्षः अभवत्। स्वं परिचाययन् मैनाकः पूर्वतन्यौ घटने वर्णयित्वा वायुदेवाय स्वस्य कृतज्ञतां प्राकटयत्। इक्ष्वाकुवंशाय सागरस्य कार्तज्ञ्यं न्यवेदयत् च। प्रत्युपकाररूपेण विश्रान्त्यवसरं कल्पयन् छायां फलानि जलं च धरन् स्वं वर्धितवान् इत्यपि असूचयत्। जितेन्द्रियः आञ्जनेयः रामकार्ये एकाग्रतां वहन् मैनाकसागरयोः आतिथ्यम् अपि पुरस्कुर्वन् हस्तस्पर्शनेन पर्वतं सन्तोष्य लङ्कां प्रति डयनम् अन्ववर्तत। वयं तु किञ्चित् कालं तस्मिन् पर्वते विश्रान्तिं स्वीकुर्वन्तः इव अतीतम् अध्वानम् अवलोकमानाः रोमाञ्चकारिणीः पूर्वघटनाः स्मरन्तः भविष्यतः प्रतीक्षां कुर्मः। सीतान्वेषणे वायुपुत्राय हनूमते दर्शितं प्रत्युपकारं दृष्ट्वा प्रीतः इन्द्रः मैनाकं पक्षकर्तनभीतेः अमोचयत्। अभयं ते प्रयच्छामि तिष्ठ सौम्य यथा सुखम् इति। मैनाकाय दत्तं वरं वयं स्वार्थम् अपि दत्तं मन्यमानाः धर्माचरणे नितरां कृतमतयः भवेम इति मम प्रार्थना। शतेन श्लोकैः मैनाकवृत्तान्तम् उक्तवन्तम् आदिकविं वाल्मीकिं वयम् इदानीम् अनुसरामः। देवाः ऋषयः च रामदूतस्य आञ्जनेयस्य पराक्रमं दृष्ट्वा तुष्टाः। तत् शौर्यं पुनरपि द्रष्टुकामाः ते सुरसाम् आश्रितवन्तः। सुरसा दक्षपुत्री नागमाता च। सूर्यसङ्काशां तां देवाः अवदन् वक्त्रं दंष्ट्राकरालं पिङ्गाक्षं च घोरं राक्षसं रूपं च स्वीकुरु। हनूमतः मार्गे विघ्नम् आचर मुहूर्तम्। ततः सः विजयं प्राप्नुयात् अथवा सः विषादं गच्छेत्। वयं तस्य पराक्रमं द्रष्टुमिच्छामः इति। देवैः उपकृता सुरसा तेषां प्रार्थनाम् अङ्गीकृत्य हनूमतः मार्गे बृहदाकारं स्वीकृत्य तं
आवृतवती। सिंहस्य मुखं मृगाः स्वेच्छया न प्रविशन्ति इति तु स्वाभाविकम्। परन्तु सुरसा हनुमन्तं सूचयति, अहं धात्रा दत्तवरा अस्मि। मम उद्घाटितस्य मुखस्य समीपे यः कोऽपि भवेत् सः मम भोजनं भवेत् इति। त्वम् अद्य भगवता दत्तः मम आहारः, प्रविश मम मुखम् इति अवदत्। एवं सूचितः आञ्जनेयः रामकार्यविषयं तां बोधितवान्। अहं मैथिलीं दृष्ट्वा रामकार्यं समाप्य स्वयं तव मुखं प्रवेक्ष्यामि इति। ब्रह्मणः वरः न उल्लङ्घनीयः, अतः मम मुखं प्रविश्य गच्छ इति अवदत् सुरसा। क्रुद्धः हनुमान् तां भाययति। मद्धरणयोग्यं कुरु तव मुखम् इति वदन् स्वं 10 योजनायतं सुरसा समम् आकारं वर्धितवान्। उभौ अपि स्पर्धमानौ परस्परम् अतिक्रामन्तौ पर्यायेण अवर्धयेताम्। हनूमतः वर्धनं दृष्ट्वा सुरसायाः आस्यं 20 योजनम् आयतम् अभवत्। ततः हनुमान् 30 योजनं गतः। ततः क्रमशः द्वयोः वर्धनं 40, 50, 60, 70, 80, 90, 100 इति योजनैः आञ्जनेयः रूपं सुरसा मुखं च वर्धितवन्तौ। बुद्धिमतां वरिष्ठः इति योग्यं कीर्तिं प्रमाणीकुर्वन् इव आञ्जनेयः यस्मिन् क्षणे सुरसायाः मुखं 100 योजनम् आयतम् अभवत्, तदा सकृत् स्वं मेघवत् अङ्गुष्ठमात्रं संक्षिप्य मुहूर्तं सुरसायाः मुखं प्रविश्य बहिः आगतवान्। बहिः च आगत्य वानरोत्तमः दाक्षायणीं वन्दनापूर्वं सूचितवान्, नमः तुभ्यं देवी, ब्रह्मदेवस्य वरः न लोपितः। इदानीम् अग्रे रामकार्ये मया प्रवर्तनीयम् इति। सन्तुष्टा नागमाता सुरसा निजरूपं धृत्वा अञ्जनापुत्रं रामकार्यसिद्ध्यर्थम् आशीर्वचनैः अन्वगृह्णात्। अग्रे गमनाय च अनुमतिं दत्तवती। मारुतिः पुनः अग्रे गमने मतिम् अकरोत्। आञ्जनेयस्य एतं 3यं पराक्रमं दृष्ट्वा सर्वाणि भूतानि साधु साधु इति हर्षोद्गारम् अकुर्वन्। वयम् अपि तस्य कौशलं चातुर्यं पराक्रमं च दृष्ट्वा मोदामहे। ईदृशः हनुमान् अस्माकं पार्श्वे यदि वर्तते तर्हि वयम् अपि बृहन्ति कार्याणि साधयितुं शक्नुमः। परन्तु कथं वयं मनुष्याः वायुपुत्रम् अस्माकं समीपे आनयामः, स्थापयामः च? स्मरणमात्रेण वयं तत् साधयितुं शक्नुमः किल? तत्सूचकः श्लोकः तु अस्ति, बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगिता अजाड्यं वाक्पटुत्वं च हनूमत्स्मरणात् भवेत् इति। यथा देवाः आञ्जनेयस्य पराक्रमेण अमोदन्त, तथा वाल्मीकिः 35 श्लोकैः सुरसाकथां संवर्ण्य अस्मान् अमोदयत्। आञ्जनेयस्य प्लवनस्य वर्णनं वाल्मीकिः अनुवर्तयति। वयं वाल्मीकिम् अनुवर्तामहे। यथा चन्द्रः कृष्णमेघैः लीलया इव आच्छादितः मध्ये मध्ये दृश्यते, तथा आञ्जनेयः मेघानां समूहे चन्द्रवत् अशोभत। आकाशे प्लवमानस्य
बृहदाकारस्य आञ्जनेयस्य छाया बृहत्तरा समुद्रतले तम् अन्वप्लवत। तया छायया आकृष्टा सिंहिका नाम्नी काचित् राक्षसी स्वदेहं वर्धयन्ती आञ्जनेयं दीर्घकाल क्षुधातृप्त्यै गलितुं निर्णीतवती। यथा प्रतिलोमेन वातेन महानौः सागरे समाक्षिप्ता भवति तथा अहं समाक्षेपम् अनुभवामि इति सिंहिकया गृहीतच्छायः कपिकुञ्जरः अचिन्तयत्। ततः पार्श्वयोः उपरि अधः च वीक्षमाणः सः तां विकृताननाम् अपश्यत्। सुग्रीवात् विघ्नरूपिण्याः सिंहिकायाः पूर्वपरिचयः प्राप्तः इत्यतः कपिश्रेष्ठः अनुद्विग्नमनः प्रमर्ष्टुं सिद्धः अभूत्। यथा सुरसा प्रसङ्गे करणीयम् अभवत् तथा अत्रापि स्वं बृहदाकारेण अवर्धयत्। सिंहिका अपि बृहन्मुखी अभवत्। तदा आञ्जनेयः आत्मानं संक्षिप्य सकृत् तस्याः मुखं प्राविशत्। पराक्रमं वीक्षितुकामाः सिद्धचारणाः तत्र उपस्थिताः। सिंहिकायाः घोरे मुखे निमज्जन्तं कपियूथपं राहुणा ग्रस्यमानं चन्द्रम् इव दृश्यमानं सविस्मयम् अपश्यन्। मुखे प्रविष्टः वानरश्रेष्ठः राक्षस्याः मर्माणि नखैः व्यदीर्य बहिरागतः। तेन नष्टप्राणा सा समुद्रे पपात। ततः आकाशप्लवनोचितम् आकारं पुनः प्राप्य आकाशे डयमानः व्यराजत। तद्भीमपराक्रमस्य साक्षिणः प्रसन्नाः सन्तः आञ्जनेयस्य कीर्तिम् उद्घोषितवन्तः। परिश्रमेण असाध्यं किमपि न स्यात् इति अस्माकं कृते ज्ञापकरूपेण प्रतिज्ञावचनानि उक्तवन्तः च। यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति इति। पूज्यः आञ्जनेयः सिद्धचारणैः पूजितः अग्रे गमनमार्गम् अपश्यत्। दशानां योजनानाम् अन्ते समुद्रस्य नीलवर्णतलात् परम् अरण्यवृक्षाणां हारित्यम् अपश्यत्। तत्र दूरे द्वीपे पर्वताः, नद्यः, वृक्षाः च दृश्याः। महाकारः राक्षसानां कुतूहलम् आकर्षेतिति मत्वा पुनः आञ्जनेयः स्वं सङ्कोचितवान्। ततः द्वीपे विद्यमानस्य त्रिकूटपर्वतस्य उन्नतशिखरे अवतीर्णवान्। ततः अमरावतीम् इव दृश्यमानां लङ्काम् अपश्यत्। सुदूरगमनं, दीर्घकालप्रयाणं, मार्गे विघ्नाः, वयमेव तम् अध्वानम् अतिक्रम्य श्रान्ताः इति अनुभवं जनयति वाल्मीकेः वर्णनम्। तत्पश्चात् स्थिरां भूमिं प्राप्य अस्माकमेव कायः क्लमपरिहारम् अभिलषति इव मनः भवति। अहो आदिकवेः काव्यमहिमा। अग्रे आञ्जनेयस्य लङ्काप्रवेशः, सीतान्वेषणं, लङ्कादहनम् इति बहवः विषयाः सन्ति। परन्तु इदानीं सुन्दरकाण्डस्य प्रथमसर्गस्य समाप्तौ वयं सर्वे मङ्गलमेव भविष्यति इति ज्ञानेन एतस्मात् कथनात् विरन्तुम् अर्हामः। अस्मिन् अवसरे वक्तुं मह्यम् अवसरं दत्तवद्भ्यः सर्वेभ्यः मम नमस्काराः।
रामो राजमणिः सदा विजयते। नमो नमः। भावयामः यत् अद्यतनभाषणं सर्वेभ्यः आसक्तिकरं ज्ञानवर्धकं च आसीत् इति। सरलबोधनार्थं भगिन्यै हार्दं कार्तज्ञं निवेदयामि। सर्वेभ्यः दर्शकेभ्यः च धन्यवादान् समर्पयामि। अधुना शान्तिमन्त्रेण एतं कार्यक्रमं समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।